अधिमासवैकुण्ठप्रापणाख्यस्तृतीयोऽध्यायः ऋषयोऽचुः नारायणो नरसखा यदुवाच शुभं वचः ऋषय ऊचुः नारायणो नरसखा यदुवाच शुभं वचः नारदाय महाभागतत्रोपद सविस्तरं श्रुत उवाच नारायण वचो रम्यं श्रूयतां द्विजसत्तमः यदुक्तं नारदायै तद् प्रवक्ष्यामि यथा श्रुतं श्रीनारायण उवाच शृणु नारद वक्ष्यामि यदुक्तं हरिणा पुरा राज्ञे युधिष्ठिरायैवं श्रीकृष्णेन महात्मना एकदा धार्मिको राजा जातशत्रुर्युधिष्ठिरः श्रुद्युते पराजितो दुष्टैर्धार्तराष्ट्रैश्छलप्यैः समक्षमग्निसम्भूता कृष्णा धर्मपरायणा दुःशासनेन दुष्टेन केचे स्वादाय करसिता आकृष्टानि च वासांसि श्रीकृष्णेन सुरक्षिता प्रसाद राज्यं परित्यज्य प्रयातः कामुकं वनम् अत्यन्तं क्लेशमापन्नः पार्थाः वन्यफलाशिनः विश्वक्वचाचिताः सर्वे राजा इव वनौकशः अथ तान् दुःखितान् द्रष्टुं भगवान् देवकी सुतः जगाम काम्यगमनं मुनिभिः परिवारितः तं दृष्ट्वा स स्वतस्तुर्देह प्राण निवागतान् पार्थः सम्बजिरे प्रीत्या श्रीकृष्णं प्रेम विह्वला ते चानीनमतां भक्त्या यमौ हरिपदाम्बुजे द्रौपदी तं ननामासु शनैः शनैरतन्द्रिता तान् दृष्ट्वा दुःखितान् पार्थान् रौरवाजिनवाससः धूलिभिर्धूसरान् रुक्षान् सर्वतः कचसंयुतान् पाञ्चालीमपि तन्वङ्गीं तादृशीं दुःखसंवृतान् तेषां दुःखमतीवोग्रं दृष्ट्वैव अतीव दुःखितः धातराष्ट्रान् दग्धुकामो भगवान् भक्तवत्सलः चक्रे कोपं स विश्वात्मा भ्रुभङ्गकुटिलेक्षणः कोटिकालकरालास्यः प्रलयाग्निरिवोत्थितः सन्दष्टौ स्फुटः स्पोचे त्रिलोकीं ज्वलयन्निव सीताभियोगसन्तप्तः साक्षात् दाशरथिर्यथा तमालोक्य तदा वीरो बिभत्सूर्जातवेपथोः उत्थाय कृष्णं तुष्टाव बद्धाञ्जलिपुटं भिया धर्मानुमोदितः शीघ्रं द्रौपद्या च तथा परहे अर्जुन उवाच हे कृष्णजगतां नाथ नाथ नाहं जगद्बहिः त्वमेव जगतां पाता मां न पासि कथं प्रभो यच्चक्षुः पातनेनैव ब्रह्मणः पतनं भवेत् किं तत् कोपेन न भवेत् को वेत्ति किं भविष्यति क्रोधं संहर संहर्तस्तात् तात् जगत्पते त्वद्विधानां च कोपेन जगतः प्रलयो भवेत् वन्दे त्वां सर्वतात्वज्ञं सर्वकारणकारणं वेदवेदाङ्गबीजस्य बीजं श्रीकृष्णमीश्वरं त्वमीश्वरो सृजः सर्वं जगदेतच्चराचरं सर्वमङ्गलमाङ्गल्यं बीजरूपः सनातनः सकथं स्वकृतं सकथं स्वकृतं हन्यात् विश्वमेका पराधतः मशकान् भस्मसात् कर्तुं को वा दहति मन्दिरम् श्रीनारायण उवाच इति विज्ञाप्य श्रीकृष्णं फाल्गुनः परवीरः बद्धाञ्जलिपुटो भूत्वा प्रणनाम जनार्दनं श्रुत उवाच हरिः क्रोधं निरस्यासु सौम्यो भूचन्द्रमा इव समालक्ष्य तदा सर्वे पाण्डवाः स्वास्थ्यमागताः प्रत्युत्फुल्लमुखाः सर्वे प्रणेमुः प्रेमविह्वलाः श्रीकृष्णं पूजयाञ्चक्रुर्वन्यैर्मूलफलादिभिः श्रीनारायण उवाच ततः प्रसन्नं श्रीकृष्णं शरण्यं भक्तवत्सलं विज्ञाया वनतो भूत्वा बृहत्प्रेम परिपूतः बद्धाञ्जलिर्गुडाकेशो नामं नामं पुनः पुनः तं तथा कृतवान् प्रश्नं यथा पृच्छति यं भवान् श्रुत्वैवं भगवान् दध्यौ मुहूर्तं मनसा हरिः ध्यात्वा स्वास्य सुहृद्वर्गं पाञ्चालीं च धृतप्रदां प्रसन्नवदनः कृष्णः सर्वलोकहिते रतः उवाच वदतां श्रेष्ठः पाण्डवानां हितं वचः श्रीकृष्ण उवाच शृणुराजन् महाभाग बिभत्सो ह्यथ यथ मद्वचः अपूर्वोऽयं कृतः प्रश्नोन्मोत्तरं वक्तुमुत्सहे एष गुह्यतरो लोके ऋषीणामपि दुर्घटः तथापि वक्षे मित्रत्वात् भक्तत्वाच्च तवार्जुन तदुत्तरमतिवोग्रं क्रमतः शृणु सुव्रत मध्वादयश्च ये मासा लवपक्षाश्च नाडिकाः
لَوَ پَوْكْسَ أَسْتَنَا دِكَهَا أَيَّامَا سْتْرِيَامَا عَرِتَبُو مُحُرْتَا نَيَنَي وَهِ هَيَ نَمْچَ يُغَا نَيْبَمْ پَرَالْدْحَانْتَهَا پَرَيْچَي أَنَّدْيُرْنَا پَهْرَلَاهَا كُوبَا بَافِي پَلَّبَ نِرْجَرَاهَا لَتَوْسَ دِدْرُبَاسَيْبَ توكسارها بعد باسه بنسبتي بورا غرام غيرها بطنها نجى يتي سرّي مولتي منتها بوجنتي سواتمنو غناه نتيشام كاشتيدا بياستي يا بوربها سوامي بردتها سويسوي ديكاري ساتتام بوجنتي فلداينها سوا سوامي يوغا ما هاتمات سوا سوامي يوغا ما هاتمات سرّي سوغاكي سالينها ادي ما سها سبوط अधिमाशः समुत्पन्नः कदाचित् पाणिमन्दनः तमोचुः सकलालोका असहायं जुगोप्सितम् अनर्हो मलमा स्वयं रविशङ्क्रमवर्जितः अस्पृश्यो मलरूपत्वात् शुभे अस्पृश्यो मलरूपत्वात् शुभे कर्मणि गर्हितः सुत्वैतर्वचनं लोकान् निरुद्योगो हतप्रभा दुःखानुतो खितिखिन्नात्मा चिन्ताग्रस्तैकमानसः मुमुर्षुरभवत् तेन हृदयेन विधूयता न किं कर्तव्य विमूढात्मा नैवोपायं तु जानता पश्चात् धैर्यं समालम्ब्य मामसौ शरणं गतः प्राप्तो वैकुण्ठभवनं यत्राहमवसं नरः अन्तर्गृहं समागत्य मामसौ दृष्टवान् परम् अमूल्यरत्नरचिते हेमसिंहासने स्थितम् तदानीं मामसौ दृष्ट्वा दण्डवत् पतितो भुवि प्राञ्जलिः प्रयुतो भूत्वा मुञ्चन्नश्रोणिनेत्रतः वाचा गद्गदया सौम्यं बभाषे धैर्यमुद्वहन् सूत उवाच इत्युक्त्वा बदरीनाथो वीरराम महामुनिः तच्छ्रुत्वा पुनरेवाह नारदो भक्तवत्सलः नारद उवाच इत्थं गत्वा भवनममलं पूर्णरूपस्य विष्णोर्भक्तिप्राप्यं जगदघहरं योगिनामप्युगम्यं यत्रैवास्ते जगदभयदो ब्रह्मरूपो मुकुन्देस्तत्पादाजं शरणमधिगः शोधिमासः किमुचे इति श्री बृहन्नारदीय पुराणे पुरुषोत्तममासमाहात्म्ये अधिमासस्य वैकुण्ठप्रापणं नाम तृतीयोऽध्यायः श्रीकृष्णगोविन्द हरे मुरारे हे नाथ नारायण वासुदेव जिह्वे पिबस्वामृतमेतदेव गोविन्द दामोदर माधवेति गोविंद गोविंद हरे मुरारे गोविंद गोविंद मुकुंद कृष्ण गोविंद गोविंद रथांग पाणे गोविंद दामोदर माधवेति गोविंद दामोदर माधवेति गोविंद दामोदर माधवेति पुरा मया प्रोक्तम जाय नाभे पद्मेन शरणाय ममादिशरे ज्ञानं परमं महिमा बभाषं यत्सूरयो भागवतं वदन्ति जय जय श्री राधे श्याम।